We are going to start now 6th standard Sanskrit portions. Pathasya nama asti saha vidyalaye pathati. Saha vidyalaye pathati. Atra vidyalaye means saptami vibhakti. Saptami vibhakti prayogaha. Saptami vibhakti prayogaha means what is the meaning of saptami vibhakti? Atra pashyantu in, on, at, among. सप्तमी विभक्तेः अर्थः कः इन ऑन एट अमांग फॉर एग्जांपल इदानीं देवालये देवः अस्ति अत्र देवालये इति सप्तमी विभक्ति सप्तमी विभक्तेः अर्थः अत्र किम् आगच्छति इन देवा इन देवालये टेंपल नेक्स्ट रामः विद्यालये पठति रामा स्टडीइंग इन स्कूल अत्र इन इति सप्तमी विभक्तेः अर्थः इदानीं पुस्तकं पश्यन्तु राहुलः विद्यालये पठति अत्र विद्यालये इति पदं सप्तमी विभक्तौ अस्ति अत्र राहुल इज स्टडीइंग इन स्कूल अत्र सप्तमी विभक्तेः अर्थः किम् आगच्छति इन इति आगच्छति नेक्स्ट नगरे अनेके विद्यालयाः सन्ति इदानीं एकम् इत्युक्ते सिंगुलर अनेकम् इत्युक्ते बहु प्लूरल नगरे इन सिटी बहवः विद्यालयाः सन्ति अत्र नगरे इति सप्तमी विभक्ति थर्ड सेंटेंस तृतीय पदं वाक्यं किं विद्यालयेषु अनेके छात्राः पठन्ति छात्राः कुत्र पठन्ति विद्यालये पठन्ति विद्यालय शब्दस्य बहुवचनं विद्यालयेषु इति प्लूरल मध्ये विद्यालय शब्दम् अस्ति सप्तमी विभक्ति बहुवचनं प्लूरल प्लूरल मध्ये विद्यालयेषु अनेके छात्राः पठन्ति नेक्स्ट राहुलस्य विद्यालयः दिल्ली नगरे अस्ति अत्र दिल्ली नगरे नगर शब्दं तु सप्तमी विभक्तौ अस्ति अत्रापि सप्तमी विभक्तेः अर्थः कः इन इन दिल्ली राहुलस्य विद्यालयः अस्ति सः विद्यालयस्य छात्रावासे वसति सः कुत्र वसति राहुलः कुत्र वसति वेयर ही इज लिविंग इन छात्रावासे अत्र छात्रावासे मीन्स इन हॉस्टल स्टूडेंट हॉस्टल वासः इत्युक्ते हॉस्टल नेक्स्ट राहुलः कुत्र वसति पूर्वमेव उक्तं वेयर इज ही इज लिविंग सः छात्रावासे वसति ही इज लिविंग इन हॉस्टल और स्टूडेंट्स हॉस्टल नेक्स्ट एतत् क्रीडाक्षेत्रम् अत्र क्रीडाक्षेत्रम् मीन्स ग्राउंड क्रीडा इत्युक्ते प्ले क्षेत्रम् इत्युक्ते ग्राउंड एतत् क्रीडाक्षेत्रम् दिस इज प्ले ग्राउंड नेक्स्ट एतत् विद्यालयस्य परिसरे अस्ति अत्र परिसरम् इत्युक्ते नियर ग्राउंड कुत्र भवति विद्यालयस्य समीपे भवति परिसरम् इत्युक्ते समीपं नियर इत्यादि अर्थः अधुना क्रीडा कालांशः इदानीम् अधुना इत्युक्ते कः अर्थः अधुना इत्युक्ते नौ अधुना इति पदस्य पर्यायपदमेकमस्ति जानन्ति वा पर्यायपदं किम् इदानीम् अधुना इत्युक्ते इदानीं नौ पीटी पीरियड् इदानीं क्रीडा कालांशः कालांशः इत्युक्ते पीरियड् इत्यर्थः पीटी पीरियड् क्रीडा इत्युक्ते पीटी आर् स्पोर्ट्स् प्ले स्पोर्ट्स् पीरियड् प्लेयिङ्ग् पीरियड् इति किमपि आगच्छति नेक्स्ट पीटी पीरियड मध्ये छात्राः किं कुर्वन्ति सर्वेपि क्रीडन्ति तदेव अत्र अस्ति छात्राः क्रीडन्ति स्टूडेंट्स आर प्लेइंग अत्र तु सप्तमी विभक्ति किमपि नास्ति नेक्स्ट सेंटेंस किम् अस्ति ते कुत्र क्रीडन्ति स्टार्ट वेयर दे आर प्लेइंग कुत्र मीन्स वेयर ते क्रीडांगणे क्रीडन्ति अत्र क्रीडांगणम् इत्युक्ते क्रीडाक्षेत्रम् इति वयं दृष्टवन्तः खलु तस्य पदस्य पर्यायपदम् क्रीडांगणम् इत्युक्ते कः अर्थः क्रीडाक्षेत्रम् इदानीम् अङ्गणं क्षेत्रं सर्वम् एकमेव अर्थः एंटानिम्स् भवति क्रीडाक्षेत्रं क्रीडांगणम् इति सर्वं नेक्स्ट छात्राः कदा क्रीडन्ति वेन् दे आर् प्लेयिङ्ग् अत्र कदा इत्युक्ते वेन् इत्यर्थः ते क्रीडाकाले क्रीडन्ति पूर्वम् अस्माभिः दृष्टं क्रीडा कालांशः इति तद्वदेव अत्रापि क्रीडा काले क्रीडा कालांशः क्रीडा काले सर्वमेव एकर्थः एव नेक्स्ट एते छात्राः कस्मिन् खेले निपुणाः अत्र खेल मीन्स् का अर्थः खेलम् आल्सो प्ले क्रीडा एव खेलमिति इति अपि अर्थे आगच्छति एते छात्राः
पादकन्दुकखेले निपुणाः सन्ति। अत्र निपुणाः इत्युक्ते कः अर्थः? निपुणाः मीन्स् टैलेंटेड। एते सर्वे पादकन्दुकखेले, पादकन्दुकखेल मीन्स् फुटबॉल, खेल मीन्स् क्रीडा, फुटबॉल क्रीडा इति अर्थः। छात्राः सर्वे निपुणाः इन फुटबॉल गेम। नेक्स्ट, राहुलः क्रिकेट खेले अपि कुशलः। अत्र अपि इत्युक्ते आल्सो, हि इज टैलेंटेड इन क्रिकेट आल्सो। सः क्रिकेट खेले अपि निपुणः अस्ति, टैलेंटेड अस्ति। नेक्स्ट, अत्र कुशलः इति आगतं। कुशलः इत्युक्ते कः अर्थः? कुशलः आल्सो निपुणस्य पर्यायपदं, मीन्स् एंटोनिम्स्। निपुणः, कुशलः, सर्वं एकस्मिन् अर्थे एव आगच्छति। अनन्तरं सः उभयोः खेलयोः निपुणः, सः टैलेंटेड इन बोथ गेम्स। अत्र उभयोः इति आगतं, पश्यन्तु इदानीं खेलयोः इति सप्तमी विभक्तेः द्विवचनम् आगतम्, अतः अत्रापि उभयोः अपि द्विवचने आगतम्। नेक्स्ट, अत्रापि निपुणः इत्युक्ते टैलेंटेड। आकाशे कृष्णाः मेघाः उच्चैः गर्जन्ति। अत्र उच्चैः गर्जन्ति इत्युक्ते रोरिंग। आकाशे इन स्काई मेघाः उच्चैः रोरिंग, अथवा गर्जन्ति इत्युक्ते रोरिंग इति अर्थः। गर्जन्ति अत्र वर्ब, धातुः भवति। नेक्स्ट, तत्कालमेव मेघाः वर्षन्ति। कस्मिन् काले मेघाः वर्षन्ति? तत्काले एव, यदा मेघः गर्जति, व्हेन मेघा क्लाउड्स रोरिंग, दैट टाइम ओनली रेन इज रेनिंग। तस्मिन् काले एव, अत्र तत्कालम् इत्यस्ति, तदपि सप्तमी प्रयोग अर्थे एव अत्र भवति। अहो, बालेषु जलं पतति, वर्षा जलं कुत्र पतति? बालानाम् उपरि, बालेषु इत्यस्ति, ऑन द चिल्ड्रन, अत्र बालेषु इन प्लूरल, बाले बालयोः बालेषु, बालेषु इति सप्तमी विभक्तेः बहुवचनम् अस्ति, प्लूरल अस्ति। वर्षा जलं केषु पतति? केषु इत्युक्ते कस्य उपरि पतति वर्षा जलं? वर्षा जलं बालेषु पतति, पूर्वमेव अस्माभिः दृष्टं, बालेषु इत्युक्ते आन् द चिल्ड्रन् रेन् इस् रेनिङ्ग्। पतति इत्युक्ते कः अर्थः? फाल्स्। बालाः शीघ्रमेव विद्यालयस्य भवने गच्छन्ति। इदानीं भवनम् इत्युक्ते कः अर्थः? भवनम् इत्युक्ते बिल्डिङ्ग्। दे आर् रन्निङ्ग् वेरि फास्ट् इन् स्कूल् बिल्डिङ्ग्। ओके, नेक्स्ट, ते खेलं त्यजन्ति। तस्मिन् काले यदा ते शीघ्रं गच्छन्ति इन स्कूल बिल्डिंग, तदानीं ते क्रीडां त्यजन्ति। त्यजन्ति मीन्स् दे लीव। नेक्स्ट, अधुना व्यायामशिक्षकः आसने तिष्ठति। इदानीम् अधुना इत्युक्ते पूर्वमेव अस्माभिः दृष्टम्, अधुना इत्युक्ते नौ इत्यर्थः। व्यायामशिक्षकः इत्युक्ते पीटी टीचर्, सः किं करोति इदानीं? सः आसने तिष्ठति। तिष्ठति इत्युक्ते हि स्टैंडिंग इन चेयर। सः छात्रेभ्यः पादकन्दुकखेलस्य नियमान् कथयति। इदानीं पादकन्दुकखेलम् इत्युक्ते अस्माभिः पूर्वमेव दृष्टं, पादकन्दुकखेलम् इत्युक्ते अर्थः कः? फुटबॉल इत्यर्थः। पादकन्दुकखेलस्य नियमान् वदति, नियमः इत्युक्ते रूल्स एंड रेगुलेशन, इज टेलिंग रूल्स एंड रेगुलेशन। छात्राः सावधानम् आकर्णयन्ति, आकर्णयन्ति इत्युक्ते दे आर लिसनिंग। नेक्स्ट, खेले तेषां रुचिः। रुचिः इत्युक्ते अत्र कः अर्थः? इंट्रेस्ट। तेषां इंट्रेस्ट कुत्र भवति? खेले, क्रीडायां। छात्राणाम् इंट्रेस्ट कुत्र भवति? स्पोर्ट्स मध्ये एव भवति। नेक्स्ट, अत्र खेले इति सप्तमी विभक्ति। शिक्षके छात्राणां पूर्णः विश्वासः अस्ति। अध्यापकस्य उपरि छात्राः विश्वासं सम्पूर्णं स्थापयन्ति। अत्र विश्वासम् इत्युक्ते बिलीवनस्। नेक्स्ट, छात्रेषु च शिक्षकाणां स्नेहः अस्ति। अध्यापकाः किं कुर्वन्ति? अध्यापकाः अपि छात्राणाम् उपरि बहु प्रेम्णा व्यवहारं कुर्वन्ति। प्रेम मीन्स् लव्। अस्मिन् पाठे अस्माभिः किं दृष्टम्? अस्मिन् पाठे सप्तमी विभक्तेः प्रयोगः कथं करणीयः, एवं तस्य अर्थः कः इति अस्माभिः दृष्टम्। पाठेऽस्मिन् सम्पूर्णतया सप्तमी विभक्तेः अर्थः एव उक्तः। पश्यन्तु अत्र इन, आन, अट, अमा, एतत् सर्वमपि सप्तमी विभक्तेः अर्थः एव। तस्य उदाहरणरूपेण देवालये देवः अस्ति। अत्र सप्तमी विभक्ति किं? देवालये। नेक्स्ट,
रामः विद्यालये पठति अत्र सप्तमी विभक्ति किं विद्यालये अनेन पाठेन अस्माकं सप्तमी विभक्ति प्रयोग ज्ञानं किञ्चिद् वर्धितम् अत्र पाठस्य नाम अस्ति मम संकल्पः अत्र पश्यन्तु पाठस्य नाम किं मम संकल्पः इदानीं संकल्पः इत्युक्ते कः अर्थः व्हाट इज द मीनिंग ऑफ संकल्पः संकल्पः इत्युक्ते वन टाइप ऑफ प्रॉमिस आर प्रतिज्ञा ओके संकल्पः इत्युक्ते प्रतिज्ञा मम मम इत्युक्ते षष्ठी विभक्ति मै मै प्रॉमिस आर मम प्रतिज्ञा मम संकल्पः इत्यर्थः मम संकल्पः तत्र प्रथमे एकः श्लोकः अस्ति श्लोकं पश्यन्तु सुखार्थी चेत् त्यजेत् विद्यां विद्यार्थी चेत् त्यजेत् सुखम् सुखार्थिनः कुतः विद्या विद्यार्थिनः कुतः सुखम् इति अत्र अर्थः कः सुखार्थी इति अस्ति सुखार्थी सुखं यः इच्छति सः सुखार्थी सर्वदा थियेटर् प्रति गच्छति सर्वदा निद्रायामेव अस्ति सर्वदा भोजनं करोति किमपि किमपि पश्यति सः एव सुखार्थी सर्वदा सुखमिच्छति चेत् सः सुखार्थी तस्य यः सुखं सर्वदा इच्छति तस्य विद्या न आगच्छति अतः सः त्यजेत् हि हाव् टु लीव् विद्यां हु सुखार्थी ओके नेक्स्ट् विद्यार्थी चेत् त्यजेत् सुखं विद्यार्थी इत्युक्ते कः स्टूडेण्ट् ओन्लि यः पठति सर्वदा सः विद्यार्थी यदा सर्वदा सुखमिच्छति सः सुखार्थी यदा सर्वदा विद्याम् इच्छति सः विद्यार्थी सः किं कर्तव्यं सुखं त्यक्तव्यं सुखम् आवश्यकं चेत् तदानीं विद्या न आगच्छति सुखं त्यजामः चेदेव अस्माकं विद्या आगच्छति नेक्स्ट् लैन् सुखार्थिनः कुतः विद्या इदानीं सर्वदा मम सुखमेव आवश्यकं सर्वदा मम निद्रा आवश्यकी सर्वदा चित्रं द्रष्टव्यं मीन्स् फिल्म् द्रष्टव्यं किमपि माल् प्रति गन्तव्यम् इत्यादि सुखम् आवश्यकं चेत् मम विद्या न आगच्छति तद्वदेव विद्यार्थिनः कुतः सुखम् इदानीं मम इच्छा किमस्ति ऐ ए एस् भाव्यं कलेक्टर् भाव्यम् इत्यादि इच्छा विद्यासम्बन्ध इच्छा अस्ति चेत् मम सुखं न आगच्छति अयमेव अर्थः अस्य श्लोकस्य सुखमावश्यकं चेत् तस्य विद्या न आगच्छति विद्या आवश्यकं चेत् तस्य सुखं न आगच्छति इति अर्थः अस्य श्लोकस्य नेक्स्ट् पश्यन्तु इदानीं राहुलः एतं श्लोकं पठति विचारयति च इदानीम् एकः राहुलः इति एकः अस्ति सः किं करोति इदं श्लोकं श्लोकमेतं पठति पठति मीन्स् रीडिङ्ग् हि इस् रीडिङ्ग् दिस् श्लोक सः पठति पठनानन्तरं विचारयति इदानीं विचारयति इत्युक्ते कः अर्थः हि इस् थिङ्किङ्ग् पठनानन्तरं सः चिन्तयति मनसि चिन्तयति नेक्स्ट् सत्यमेतत् अलसस्य कुतः विद्या एतत् श्लोकं सत्यमेव सत्यमित्युक्ते ट्रू इदं श्लोकम् अयं श्लोकः सत्यमेव अलसस्य कुतः विद्या इदानीम् अलसः इत्युक्ते कः अर्थः लेसि लेसिनेस् यस्य लेसिनेस् भवति तस्य विद्या न आगच्छति इत्यर्थः अद्य नववर्षस्य प्रथमः दिवसः प्रथमः दिवसः इत्युक्ते कः अर्थः फस्ट् डे कस्य फस्ट् डे न्यू इयर्स् फस्ट् डे अद्य नववर्षस्य नव मीन्स् न्यू नूतनं न्यू इयर्स् फस्ट् डे टुडे अद्य मीन्स् टुडे अहं सङ्कल्पं करोमि अहमेकं प्रतिज्ञां स्वीकरोमि अहमेकं प्रामीस् करोमि किं करोमि अद्य न्यू इयर् मध्ये अद्य प्रभृति अहम् अलसः न भविष्यामि फ्रम् टुडे अलसः न भवामि लेज़ीनेस् अहं त्यजामि अहं लेज़ी पीपल् न भवामि न्यू इयर् प्रभृति आरभ्य अहं लेज़ीनेस् त्यजामि इत्यर्थः नेक्स्ट् समये पठिष्यामि समये खेलिष्यामि स्कूल् मध्ये पठनीयं ग्रौण्ड् मध्ये खेलनीयं स्कूल् समये पठनीयं यदा स्कूल् भवति 9 to 4 तदानीं किं कुर्मः वयं पठामः तदनन्तरम् आफ्टर् द 4 o'clock वि आर् पेयिङ्ग् यदा पठनीयं तदा इतः परं पठामि यदा खेलनीयं मीन्स् यदा प्लेयिङ्ग् कर्तव्यं तदानीम् अहं करोमि क्रीडां नेक्स्ट् माता पिता पितामहः च
मम पूज्याः आदरणीयाः. ऐ हैव टू प्रे मै फादर मदर एंड ग्रैंडफा. आदरणीयाः इत्युक्ते संस्कृते मर्यादा दातव्या इत्यर्थः. अहं तेषाम् आज्ञां पालयिष्यामि. आज्ञाम् इत्युक्ते तेषां वचनमहं पालयामि इत्यर्थः. दूरभाषेन मित्रैः सह सुचिरं वार्तालापं न करिष्यामि. बहुकालं मित्रैः सह मम मित्रेण सह दूरभाषेण मीन्स् मोबैल् द्वारा न भाषां करोमि. यदा आवश्यकं तदानीं फोन् कृत्वा स्थापयामि इत्यर्थः. बहुकालं न भाषणीयं. नेक्स्ट्, शीघ्रपक्वभोजनं नित्यं न खादिष्यामि. अत्र शीघ्रपक्वभोजनम् इत्युक्ते कः अर्थः? फास्ट् फुड् भोजनं. बहुवारं न खादामि फास्ट् फुड् इत्यर्थः. समीचीनभोजनमेव इतः परम् अहं खादामि, फास्ट् फुड् इत्यादिकं न खादामि इत्यर्थः. नेक्स्ट्, तदा एव पितामहः आगच्छति वदति च. एवं राहुलः चिन्तयन् अस्ति, तस्मिन् समये राहुलस्य पितामहः आगच्छति. पितामहः इत्युक्ते कः अर्थः? ग्रैंडफा आगच्छति. इस् कमिङ्ग्. वत्स, त्वं स्वाध्यायं करोषि. भवान् किं करोति इदानीं? पठन् अस्ति. स्वाध्याय मीन्स् पठन् अस्ति. शोभनं, शोभनं मीन्स् गुड्. इतः परं त्वं किं करिष्यसि? पठनात् अनन्तरं भवान् किं करोति इति कः पृच्छति? पितामहः पृच्छति. पितामहः इत्युक्ते कः अर्थः? ग्रैंडफा इत्यर्थः. राहुलः वदति पितामहस्य प्रश्नस्य उत्तरं कः वदति? राहुलः वदति पितामह पाठं पठित्वा अहं लेखं लेखिष्यामि इति वदति. लेखं मीन्स् एकं पत्रमहं लिखामि, पठनं समाप्य अहं लिखामि इति सः वदति. नेक्स्ट्, लेखं समाप्य सः किं करोति? लेखं लिखित्वा अहं बहिः गमिष्यामि. हि इस् गोयिङ्ग् टु औट्सैड्. बहिः मीन्स् औट्सैड्. नेक्स्ट्, अहं मित्रैः सह क्रीडिष्यामि. अस्तु, बहिः गत्वा किं करोति भवान्? अहं मित्रैः सह क्रीडिष्यामि. क्रीडिष्यामि इत्युक्ते हि इस् प्लेयिङ्ग् वित् हिस् फ्रेण्ड्. क्रीडित्वा दुग्धं पास्यामि. क्रीडादनन्तरं सः किं करोति? दुग्धं पिबति. दुग्धं मीन्स् क्षीरं, मिल्क् इत्यर्थः. तत्पश्चात् दूरदर्शने खेलकार्यक्रमं द्रक्ष्यामि. इदानीं द्रक्ष्यामि इत्यस्ति. द्रक्ष्यामि इत्युक्ते पश्यामि इत्यर्थे एव द्रक्ष्यामि इत्यस्ति. द्रक्ष्यामि इत्युक्ते कः अर्थः? पश्यामि इति पास्ट् टेन्स्. ओके, सारि, द्रक्ष्यामि इत्युक्ते फ्यूचर् टेन्स्. अहं मित्रैः सह क्रीडिष्यामि इति अस्ति खलु. ततः परं सः किं करोति? तत्पश्चात् दूरदर्शने खेलकार्यक्रमं द्रक्ष्यामि इति सः वदति. खेलकार्यक्रमम् इत्युक्ते स्पोर्ट्स् प्रोग्राम्. नेक्स्ट्, यदा जनकः आगमिष्यति तदा भोजनं खादिष्यामि. जनकः इत्युक्ते तस्य फादर्. यदा सः आगच्छति तदानीमहं भोजनं स्वीकरोमि. भोजनं खादित्वा अवशेषम् अभ्यासकार्यं करिष्यामि. अभ्यासकार्यम् इत्युक्ते अत्र होम्वर्क्. भोजनं समाप्य अहं होम्वर्क् करोमि. ततः शयनाय गमिष्यामि. इदानीं होम्वर्क् अपि समापितवान् सः. ततः परं किं करोति? ततः परं शयनाय स्वकीय रूम् प्रति गच्छति. तदानीं पितामहः पृच्छति, किं न स्मरसि अद्य शनिवासरः? किं भवान् न स्मरसि? स्मरासि मीन्स् रिमेम्बर्. किं भवान् न रिमेम्बर् अद्य साटर्डे? शनिवासरः मीन्स् साटर्डे. तथा तव पिता चेन्नैनगरं गतः. सः चेन्नैनगरं प्रति गतवान्. हा, स्मरामि अहं, सः रविवासरे खलु आगमिष्यति. श्वः रविवासरः अस्ति. हा, या, यस्, हीस् गान् चेन्नै. सो हीस् कमिङ्ग् टुमारो ओन्ली. रविवासरे आगमिष्यति. रविवासरः मीन्स् सण्डे. श्वः रविवासरः अस्ति, टुमारो सण्डे. अधुना राहुलः सर्वं कार्यं स्वसङ्कल्पानुसारं नियमपूर्वकं करोति. इदानीं नौ, अधुना मीन्स् नौ, राहुलः सर्वं कार्यं नियमपूर्वकं एवं सङ्कल्पानुसारं. सङ्कल्पः इत्युक्ते कः अर्थः? मया उक्तं प्रामिस्, अ टैम् टेबल्. तस्य प्रामिस् अनुसारं, तस्य प्रतिज्ञानुसारं सर्वं कार्यं सः समापयति. सः ततः परं किं करोति? यथासमयं विद्यालयं गच्छति. इदानीं यथासमयम् इत्युक्ते वेन् ही हेव् टु गो स्कूल्, दट् टैम् ओन्ली ही गोयिङ्ग् स्कूल्. नेक्स्ट्, सः प्रतिदिनं व्यायाम
योगाभ्यासं वा करोति इदानीं व्यायामं व्यायामं इत्युक्ते कः अर्थः प्राणायामं नेक्स्ट किमपि पद्मासनं सूर्यनमस्कारः इत्यादयः व्यायामं नेक्स्ट योगः योगः इत्युक्ते योगासनादयः तस्य अभ्यासं करोति सः प्रतिदिनं एवं सः पूर्णरूपेण स्व अध्यायं स्वास्थ्यं च रक्षति हि इस् प्रोटेक्ट किं सः तस्य स्वास्थ्यं तस्य हेल्थ एंड तस्य एजुकेशन आर स्टडी हि इस् प्रोटेक्ट राहुलस्य दिनचर्यां दृष्ट्वा पितामहः संतुष्टः भवति इदानीं राहुलस्य दिनचर्या तस्य टाइम टेबल दृष्ट्वा तस्य पितामहः मीन्स तस्य ग्रैंडफादर संतुष्टः हि इस् हैप्पी नाउ सः पौत्रं वदति तस्य पौत्रस्य कृते सः वदति वत्स अहं प्रसन्नः अस्मि सः वदति अहम् इदानीं सन्तोषेण अस्मि भवतां टाइम टेबल दृष्ट्वा भवतां कर्म दृष्ट्वा सफलः भव नववर्षः शुभः अस्तु इदानीं नववर्षः इत्युक्ते कः अर्थः न्यू इयर गुड भवतु तव धन्यवादाः पितामहः भवते अपि नववर्षः शुभं भवतु इति तस्य पौत्रः वदति कः राहुलः वदति भवतामपि न्यू इयर शुभं भवतु मीन्स गुड भवतु इति भवति वदति धन्यवादाः इत्युक्ते कः अर्थः थैंक्स